ईपीजी पाठशालाय सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धीपरिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम सीएसएसएन मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे असिद्धं बहिरंगमंतरंगे इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः एवं सन्ति। पूर्वोपस्थितनिमित्तकत्वस्य अन्तरङ्गत्वप्रतिपादनम्। इदम् अन्तरङ्गत्वं लोकन्यायसिद्धम् इति निरूपणम्। अन्तरङ्गत्वे द्वैविध्यप्रदर्शनम्। पूर्वस्थानिकम् अन्तरङ्गम् इति मतखण्डनम्। उत्तरपदाधिकारस्त बहिरङ्गासिद्धत्वविचारः। एवं रीत्या अत्र विचाराः प्रस्थूयन्ते। पूर्वस्मिन् पाठे धातोः पूर्वम् उपसर्गयोगः भवति वा, साधनबोधकप्रत्यययोगः भवति वा इति विचार्य अन्ततः सिद्धान्तरूपेण धातोः पूर्वं साधनबोधकप्रत्ययेनैव योगः भवति, अनन्तरमेव उपसर्गेण योगः भवति इति सप्रमाणं निरूपितम्। तदनन्तरं धातूपसर्गयोः कार्यम् अन्तरङ्गम् इति विषये, कीदृशम् उपसर्गनिमित्तं कार्यम् अन्तरङ्गं भवति इति तत्र विशिष्टम् एकं लक्षणं सप्रमाणं ग्रन्थकारेण प्रतिपादितम्। तच्च लक्षणं पूर्वस्मिन् पाठे अस्माभिः अधीतम्। तदनन्तरं विशेषापेक्षं बहिरङ्गं, सामान्यापेक्षम् अन्तरङ्गम् इति लक्षणे न शास्त्रसम्मते इति तत्र मतुप्सूत्रभाष्योक्तम्। एकदेशयुक्तिः इति सप्रमाणं निरूपितम्। अतः विशेषापेक्षं बहिरङ्गं, सामान्यापेक्षम् अन्तरङ्गम् इति विचारः शास्त्रे न कर्तव्यः इति ग्रन्थकारस्य आशयः तत्र स्पष्टं निरूपितम्। अग्रे इदानीम् अस्मिन् पाठे पूर्वं यस्य निमित्तं भवति तत् कार्यम् अन्तरङ्गं भवति, यस्य निमित्तं किञ्चित् अनन्तरं भवति तादृशं कार्यं बहिरङ्गं भवति इति एतादृश अन्तरङ्गबहिरङ्गभावः शास्त्रे स्वीक्रियते इति निरूप्यते। अतः इदानीं पूर्वं यस्य निमित्तं भवति तदन्तरङ्गं भवति, अनन्तरं यस्य निमित्तं भवति तत् बहिरङ्गं भवति इति शास्त्रकाराणाम् आशयः अस्ति इति मन्तव्यम्। तस्य अस्य उदाहरणम् एकं प्रदर्श्यते, असुश्रुवत् इति। असुश्रुवत् इति रूपं श्रुधातोः लुङ्लकारे प्रथमपुरुष एकवचने तिप्रत्यये इतश्च इत्यनेन इकारलोपे लुङ्लङ् षुडदात्तः इत्यनेन धातोः अडागमे आ सृ तु इति स्थिते, निसृदृसृभ्यः कर्तरि चङ् इत्यनेन चिलिप्रत्ययस्य स्थाने चङादेशः, चङादेशे अकार एव शिष्यते, आ सृ आ तु इति भवति। इदानीं चङि इत्यनेन धातोः द्वित्वं भवति, द्वित्वे आ सृ सृ आ तु इति जाते। इदानीं पूर्वोऽभ्यासः इत्यनेन आदौ विद्यमानसृ इत्यस्य अभ्याससंज्ञायां हलादिशेषे ह्रस्वादिकार्याणि अभ्यासकार्याणि प्रवर्तन्ते, तदानीम् असु सृ आ तु इति भवति। इदानीं अचिसृधातु ब्रुवां योरियङौ इत्यनेन उवङादेशे असुश्रुव् आ तु मेलने असुश्रुवत् इति रूपं भवति। प्रकृते अत्र असुश्रु आ तु इत्यवस्थायां तिपन्निमित्तीकृत्य
श्रू इत्यस्य पुगन्तलघुपदस्य च इत्यनेन लघुपदगुणः प्राप्नोति, चङन्निमित्तीकृत्य ओङादेशः प्राप्नोति। तदानीं किं कार्यं कर्तव्यम् इति चेत्, एतयोः उभयोः परनिमित्तकत्वम् अस्ति, अतः उभयोः शास्त्रयोः परनिमित्तकत्वं समानमस्ति। अतः किं कर्तव्यम् इति चिन्तने तदानीं पूर्वोपस्थितनिमित्तकत्वम् ओङादेशस्य अस्ति। तत्र एवमस्ति, असुश्रु आतु इति खलु, अतः इदानीं चङ्वर्णनिमित्तीकृत्यैव श्रु इत्यत्र उकारस्य उपधातुं वर्तते। अतः तदपेक्षया पूर्वं यः तत्र विद्यमानः यः चेङ् अस्ति तमेव निमित्तीकृत्य अत्र ओङादेशः प्राप्नोति। अतः पूर्वोपस्थितनिमित्तकत्वात् ओङादेशः अन्तरङ्गः भवति, अतः अन्तरङ्गत्वात् ओङादेशे असुश्रु आतु असुश्रुवतु इति रूपं भवति। तदानीं पुनः तदनन्तरं लघुपदगुणस्य प्राप्तिः नास्ति। अत्र गुणस्य निमित्तचतुष्टयम् अपेक्षते, लघ्वीम् उपधाम् अङ्गं सार्वधातुकम् इति। उवङः निमित्तचतुष्टयम् अपेक्षते, अजादित्वं प्रत्ययत्वं वर्णान्तत्वं धातुत्वम्। अतः एवं निमित्तचतुष्टयम् उभयोरपि समानमस्ति, परनिमित्तकत्वमपि उभयोः समानमस्ति। अत्र पूर्वोपस्थितनिमित्तकत्वरूप अन्तरङ्गत्वमादायैव ओङादेशः कर्तव्यः इति। अत्र अस्मिन् पक्षे अत्र पक्षेपि अङ्गशब्दः निमित्तपर एव, तत्र पूर्वमेव पूर्वेषु पाठेषु अस्माकम् आगतं, सप्तम्याद्यन्ततया उपात्तं शब्दस्वरूपमेव अत्र अङ्गशब्देन गृह्यते इति कथनात् एतादृशं पूर्वोपस्थितनिमित्तकम् अन्तरङ्गं शास्त्रसम्मतम् अस्ति इति ज्ञायते। इदम् अन्तरङ्गत्वं लोकन्यायसिद्धमस्ति। तत्र लोके एवमस्ति, मनुष्योऽयं प्रातरुत्थाय स्वशरीरकार्याणि करोति, ततः सुहृदां ततः सम्बन्धिनाम् इति। एतद्वचनं भाष्यकाराणामेव अस्ति। तत्र एवमस्ति स्थितिः, कदाचित् कश्चिदस्ति तेन अन्येषां कार्याण्यपि कर्तव्यानि, अन्येषामपि कार्याणि अनेन कर्तव्यं। तस्मिन् समये अयं प्रथमतः किं करोति, अन्येषां कार्याणि आदौ करोति वा अथवा स्वीयानि कार्याणि करोति वा इति चेत्, प्रथमतः स्वीयानि कार्याणि कृत्वा तदनन्तरं भाष्यकारेण उक्तं ततः सुहृदां, सौहार्द्यम् अस्ति अतः सुहृद्विषये, अतः सुहृत् कार्यम् अनन्तरं करोति, ततः सम्बन्धिनाम् अवश्यकर्तव्यत्वेन, सम्बन्धिनाम् अपि कर्तव्यम् अस्ति इत्यासेन सम्बन्धिनां कार्यं करोति, अतः प्रथमतः स्वीयानि कार्याणि करोति इति भाष्यकारेणैव उक्तम्। अतः अत्रापि इदानीं स्वं निमित्तीकृत्य यदि कश्चित् किञ्चित् कार्यं प्राप्नोति चेत् तत्कार्यं प्रथमतः प्रवर्तयति तच्च शास्त्रं। प्रकृते असुश्रु आतु इत्यवस्थायां चङन्निमित्तीकृत्य अत्र ओङादेशः स्वीयं कार्यमस्ति, अतः तत्कार्यम् अत्र प्रवर्तते। गुणः इति चेत् गुणस्य प्राप्त्यर्थम् अकारस्य चङः उपधासम्पादनार्थं चङः आवश्यकता अस्ति, अतः अत्र अन्तरङ्गं कार्यं भवति, ओङादेशः प्रवर्तते इति। अतः इदम् अन्तरङ्गत्वं लोकन्यायसिद्धमस्ति इति। सति सम्भवे लोकविरुद्धं शास्त्रमपि न बोधयति। एवमेव शास्त्रेपि अर्थानामपि जातिव्यक्तिलिङ्गसङ्ख्याकारकाणां बोधक्रमः अपि एवमेव अस्ति। प्रथमतः जातिनिमित्तकानि कार्याणि प्रवर्तन्ते, ततः परं व्यक्तिनिमित्तकानि कार्याणि,
తదనంతరం లింగ నిమిత్తకాని కార్యాణి, తతఃపరం సంఖ్యా నిమిత్తకాని కార్యాణి, అంతే కారక ప్రయుక్తాని కార్యాణి భవంతి ఇది తత్ర తత్ర సంద సతి సందర్భే అస్మాకం కృతే శాస్త్రేషు ఆగచ్చంతేవ. అతః తత్క్రమేణేవ తత్తత్ కార్యాణి ఏ యథా అర్థక్రమః ఉక్తః తేనైవ క్రమేణ తత్ప్రయుక్త కార్యాణ్యపి ఉత్పద్యంతే భవంతి ఇది శాస్త్రకారాణాం నిర్ణయః. ఏతాదృశం అంతరంగం లోకన్యాయసిద్ధం, ఏతాదృశం అంతరంగత్వం లోకన్యాయసిద్ధం అస్తి ఇత్యత్ర అచఃపరస్మిన్ ఇది సూత్రభాష్యమపి అస్మాకం కృతే ప్రమాణభూతమస్తి. తత్ర పట్వ్యా ఇత్యత్ర పటు అంతరంగత్వాత్ పూర్వం పూరయణాదేశ పరయణాదేశస్య బహిరంగతయా అసిద్ధత్వాత్ ఇది భాష్యకారేణ ఉక్తం. తత్ర ఇత్థం పట్వ్యా ఇతి రూపం తత్ర పదస్య విభజ్యాన్వాఖ్యానపక్ష అత్ర స్వీకర్తవ్య. పటు శబ్ద అస్తి, ఉకారాంత అస్తి, తస్య ఓతో గుణవచనాత్ ఇచ్చనైన ఉదంతాత్ గుణవాచన ంగీష్ స్యాత్ ఇచ్చనైన ంగీష్ ప్రత్యయ. ంగీష్ ప్రత్యయే పటు ఈ. అస్మాత్ తృతీయా విభక్తి ఏకవచనే టా ప్రత్యయ. టా ప్రత్యయ పటు, టా ప్రత్యయ ఆకార శిష్యతే పటు ఈ ఆ ఇత్యవస్థాయా ఉకారస్య పటు ఇది ప్రాతిపదిక ప్రాతిపదికాంతే విద్యమాన ఉకారేణ ఈకారస్య యణ ఈకారపరకత్వాత్ యణాదేశ ప్రాప్నోతి. నీష్ఘటక ఈకారస్య ఆకారే పరే యణాదేశ ప్రాప్నోతి. కహ కర్తవ్యః ఇది చేతు అత్ర భాష్యకారేణ ఉక్తం అంతరంగత్వాత్ పూర్వం పూర్వయణాదేశః. యది అత్ర పరయణాదేశః ప్రవర్తతే చేతు తదానీం రూపం పట్వ్యా ఇతి న భవతి, పటుయా ఇతి రూపం భవతి. ఇదానీం అత్ర ఉభయోః యణాదేశయోః ఏకస్మిన్నేవ కాలే ప్రాప్తిః అస్తి. అతః తదానీం పూర్వస్థానికత్వేన పూర్వం పూర్వయణాదేశః ప్రవర్తతే, తదనంతరం పరయణాదేశః భవతి. తథా చేత్ పట్వ్యా ఇతి రూపం సిద్ధ్యతి. అనేన భాష్యేణ కిం జ్ఞాయతే ఇతి చేత్, మనుష్యోయం ప్రాతరుత్య ప్రథమం స్వశరీర కార్యాణి కరోతి తతస్సురుదాం తతస్సంబంధినాం ఇతి కథనేన. పట్వ్యా ఇచ్చత్ర అంతరంగత్వాత్ పూర్వం పూర్వయణాదేశ తదనంతరం పరయణాదేశస్య బహిరంగతయా సిద్ధత్వాత్ ఇతి కథనేన చ సమకాల ప్రాప్త బహిరంగా సిద్ధత్వం సిద్ధత్వ విషయేవ పూర్వోపస్థితం నిమిత్తం అంతరంగం ఇది వ్యవహార కర్తవ్యః ఇది ప్రతీయతే. పదస్య విభజ్యాన్వాఖ్యానపక్షే యుగపతు ఉభయోః యణాదేశయోః ప్రాప్తౌ పూర్వప్రవృత్తినియామకం భవతి యథా పట్వ్యా. లోకన్యాయేన సకృదేవ సర్వేషాం కార్యప్రవృత్తౌ నియమః. అతః సమకాలప్రాప్త బహిరంగా బహిరంగా సిద్ధత్వ విషయే ఏవ ఏవం పూర్వోపస్థితి నిమిత్తకత్వం అంతరంగత్వం ఇది వ్యవహారః. నతు జాత బహిరంగా సిద్ధత్వ విషయే. జాత బహిరంగా సిద్ధత్వ విషయే ఏతాదృశం అంతరంగత్వం న స్వీక్రియతే ఇచ్చత్రాపి భాష్యమేవ ప్రమాణత్వేన ప్రదర్శయతి నాగేశభట్టః. తత్ర అత ఏవ వాయువోః ఇచ్చత్ర వలిలోపః యణః స్థానివత్వేన వారితః ఇది. వాయువోః ఇతి రూపం కథం భవతి ఇది చేత్, వాయు శబ్దస్య వాయు ఇతి ప్రాతిపదికాత్ షష్ఠీ ద్వివచనే ఓస్ ప్రత్యయే వాయు ఓస్ ఇది స్థితే ఇకోయణచి ఇచ్చనైన యణాదేశే వాయువోస్ ఋత్వే విసర్గే వాయువోహ ఇతి రూపం భవతి. తత్ర వాయువోహ ఇతి యదా రూపం జాతం తదానీం యకారస్య వకారః పరత్వేన అస్తి. అతః లోపోవ్యోర్వలి ఇచ్చనైన యకారస్య వల్పరకత్వాత్ లోపః కుతోన ఇత్యాశంకాం కృత్వా తత్ర ఏవం సమాహితం. యణాదేశః కృతః ఖలు యణాదేశస్య అచః పరస్మిన్ పూర్వవిధౌ ఇచ్చనైన స్థానివద్భావః క్రియతే.
परनिमित्तः अजादेशः उकारः वा उकारस्थानिकः वकारः स्थानिवत् स्यात्। उकारस्थाने यणादेशः नाम वकारः खलु कृतः, अतः वकारस्य स्थानि परनिमित्तः अजादेशः वकारः स्थानिवत् स्यात् उकारवत् स्यात्। स्थानिभूतः यः अच् उकारः ततः पूर्वत्वेन दृष्टस्य यकारस्य लोपो व्योर्विलीचनेन लोपे कर्तव्ये। स्थानिवद्भावे सति यण् पदे वल्परकत्वाभावात् अत्र वलिलोपः न भवति इति समाहितम्। यदि जातबहिरङ्गासिद्धत्वविषयेपि पूर्वस्थानिकम् अन्तरङ्गम् इति पूर्वोक्तरीत्या पूर्वनिमित्तकम् अन्तरङ्गम् इत्यस्य प्रवृत्तौ, तदानीम् अत्र यकारस्य वायु ओस् इत्यवस्थायाम् अत्र यः यणादेश वलिलोपे कर्तव्ये, वलिलोपः तत्र वकारनिमित्तकः अस्ति, अतः अन्तरङ्गे वलिलोपे कर्तव्ये, बहिर्भूत ओस् निमित्तकत्वेन खलु यणादेशः कृतः, अतः यणादेशः बहिरङ्गः भवति। अतः अन्तरङ्गे लोपो व्योर्वलीचनेन वलिलोपे कर्तव्ये, बहिरङ्गस्य यणादेशस्य असिद्धत्वात् तत्र लोपो व्योर्वलीचनेन लोपः न भवति इति वारयितुं शक्यते। तथा अकृत्वा अत्र स्थानिवद्भावेन भाष्यकारेण वारणं कृतम्। अतः अनेन ज्ञायते जातबहिरङ्गासिद्धत्वविषये एतादृशं लक्षणं न घटते इति। अत्र केचन वदन्ति भाष्यकारेण वायुवोः इत्यत्र वलिलोपः यणः स्थानिवत्त्वेन कुतः वारितः, अतः वलिलोपविषये अन्तरङ्गपरिभाषा न प्रवर्तते इति। यतः अत्र वलिलोपः खलु कर्तुं वलिलोपः कर्तुं वयम् उद्युक्ताः खलु, अतः वलिलोपे अन्तरङ्गपरिभाषा न प्रवर्तते, अतः अत्र इदानीं यकारस्य लोपः प्राप्नोति, तल्लोपवारणार्थम् अत्र स्थानिवद्भावं स्वीकृत्य भाष्यकारेण वारणं कृतम्। अतः इमां युक्तिं स्वीकृत्य अत्र एतादृश अन्तरङ्गं केवलं समकालप्राप्तबहिरङ्गासिद्धत्वविषये एव, जातबहिरङ्गासिद्धत्वविषये न स्वीक्रियते इति कल्पयितुं न शक्यते खलु इति चेत् तेषां समाधानमुच्यते, बलिलोपे अन्तरङ्गपरिभाषा प्रवर्तते इति महता ग्रन्थेन पूर्वं प्रतिपादितं। तत्र व्रश्च इत्यादिस्थलेषु तत्र उपदेशे व्रश्चधातौ विद्यमानस्य वकारस्य लोपो व्योर्वलीचनेन लोपः कुतो न भवति इत्याशङ्कां कृत्वा तत्र उपदेशसामर्थ्यात् न भवति इति महता ग्रन्थेन पूर्वं निरूपितमेव। अतः वलिलोपे अन्तरङ्गपरिभाषा न प्रवर्तते इत्याशेन स्थानिवद्भावः इति भाष्यकारेण उक्तम् इति न मन्तव्यम्। केचन यथा पूर्वं निमित्तम् अस्ति चेत् तदन्तरङ्गम् इत्युक्तं, तद्वत् पूर्वस्थानिकम् अन्तरङ्गम् इति वदन्ति। यस्य स्थानी पूर्वमस्ति तत्कार्यम् अन्तरङ्गं, यस्य स्थानी अनन्तरम् अस्ति परमस्ति तत् बहिरङ्गम् इति एवं वदन्ति। एतेषां रीत्या अत्र अङ्गशब्दः स्थानपर इत्यर्थः, अङ्गम् इत्यस्य स्थानम् इत्यर्थः। परं पूर्वस्थानिकम् अन्तरङ्गं परस्थानिकं बहिरङ्गम् इति विचारः शास्त्रसम्मतः नास्ति इति अग्रे अयं वक्ष्यति। सम्प्रति तेषां मतस्य उदाहरणमेकं प्रदर्श्यते। अतिशयेन सृग्वी सृजिष्ठः इति रूपं भवति। अत्र सृजशब्दस्य अस्मायामेधास्रजो विनिः इत्यनेन विनिप्रत्ययः, विनिप्रत्यये अस्ति सृग्विन् इति भवति। तस्मात् अतिशयेन सृग्वी इत्यर्थे इष्टन् प्रत्ययः, इष्टन् प्रत्यये सृग्विन् इष्ठ इति स्थिते, इदानीम् अत्र इष्टन् प्रत्यये परे टिलोपः प्राप्नोति, अत्र विन् प्रत्ययः खलु कृतः खलु, अतः विन्मतोर्लुक् इत्यनेन इष्टन् प्रत्यये परे विन् प्रत्ययस्य लुक् प्राप्नोति। सृग्विन् इष्ठ इत्यवस्थायाम् इदानीं टिलोपः
ఇన్ ఇచ్చే టిలోపః ప్రాప్నోతి, విన్మతోర్లకు ఇచ్చనైన విన్ ఇచ్చే లోపః ప్రాప్నోతి. తదానీం యస్య స్థానం పూర్వం అస్తి తచ్ అంతరంగం ఇది ఖలు ఇదానీం పూర్వస్థానికం అంతరంగం ఇది పక్షే తథా చేత్ ఇదానీం ఇష్ట టిలోపస్య స్థాని ఇన్ అస్తి, విన్మతోర్లుకు ఇత్యస్య స్థాని విన్ అస్తి. అతః విన్మతోర్లుకః అత్ర అంతరంగత్వం అస్తి. అంతరంగత్వాత్ విన్మతోర్లుకి చనేన విన్ ఇచ్చస్య లుక్ భవతి. లుకి సతి స్రజ్ ఇష్ట, ఇదానీం స్రజిష్టః ఇచ్చనేన ఇది రూపం భవతి ఇది సమాహితం. స్రగ్విన్ ఇష్ట ఇది రూపం భవతి ఇది. ఇదానీం అత్ర పరనిమిత్తకం అస్తి చేత్ బహిరంగం భవతి ఇది కథయామశ్చేత్, పరనిమిత్తకత్వ స్వీకారే టిలోపస్యాపి పరనిమిత్తకత్వం అస్తి, ఇష్టన్ ప్రత్యయ పరేవ టిలోపః, ఇష్టన్ ప్రత్యయ పరేవ వినః అపి లోపః. అతః పరనిమిత్తకత్వం ఉభయోరప్యస్తి ఇది మత్వా తాదృశం అంతరంగత్వం స్వీకర్తుం న శక్యతే ఇది. అతః అంగం ఇత్యస్య స్థానం ఇది ఏతేషాం ఆశయః. పరంతు గ్రంథకారః వదతి అంగశబ్దస్య స్థానిపరత్వం కుత్రాపి నాస్తి భో, అంగశబ్దస్య నిమిత్తపరత్వమేవ అస్తి. అతయవ సప్తమ్యాద్యంతతయా ఉపాత్తం శబ్దస్వరూపమేవ నిమిత్తత్వేన గృహ్యతే ఇది పరిభాషాయాః ఆరంభే ఏవ గ్రంథకారేణ ఉక్తం. ఇదానీం అత్ర కథం సృజిష్టః ఇచ్చత్ర కథం ఇది చేత్, తత్ర స్రగ్విన్ ఇష్ట ఇచ్చవస్థాయాం విన్మతోర్లుకు ఇచ్చనేన లుకు విశిష్య వినః ఏవ విహితః, విన్ ప్రత్యయస్యేవ విహితః. అతః విశిష్య విధానాత్ అత్ర విన్మతోర్లుకు అపవాదశాస్త్రం భవతి. అతః ఇదానీం అపవాదత్వాత్ విన్ వినః లోపే సతి స్రజిష్టః ఇతి రూపం భవత్యేవ. భాష్యకారేణ తదనంతరం ఏవమపి విచారః కృతః. ఇదానీం వినః లోపః యదా కృతః తదానీం స్రజ్ ఇష్ట ఇది భవతి. ఇదానీం ఇష్టవద్భా ఇష్టన్ ప్రత్యయ పరేట్టి లోపః కుతోను భవతి. ఇదానీమపి స్రజ్ ఇచ్చత్ర అజ్ టి అస్తి, అతః తస్య లోపః ఇదానీం ప్రాప్నోతి ఇత్యాశంకాం కృత్వా ప్రకృత్యైకాచ్ అంటే ఇష్టని పరే ఏకాచ్ ప్రకృత్యా తిష్టతి. యది ఈ స్రజ్ ఇష్టం ఇష్ట ఇత్యవస్థాయాం యది టిలోపః భవతి చేత్ తదానీం ఏకాచ్ రహితః భవతి సృ ఇది. అతః తథా న ప్రకృత్యైకాచ్ ఏకాచ్ ప్రకృత్యా తిష్టతి, ఏకాచ్ అవశ్యం తత్ర భవితవ్యమేవ ఇది కథనాత్ అత్ర పునః లోపః భవతి ఇది భాష్యకారేణ సమాహితం. ఇదానీం పూర్వస్థానికం యది అంతరంగం ఇది కథయామశ్చేత్ తదానీం స్రజ్ ఇష్ట ఇచ్చత్ర పూర్వస్థానికత్వేన ఇదానీం అత్ర టిలోపః ప్రాప్నోతి. టిలోపః కస్య ప్రాప్నోతి? అజ్ ఇచ్చస్య ప్రాప్నోతి. అతః పూర్వస్థానికత్వేన టిలోపః అంతరంగః భవతి. అంతరంగత్వాత్ తాదృశే టిలోపే కర్తవ్యే బహిరంగస్య పూర్వం కృతస్య విన్మతో లోపస్య అసిద్ధత్వేన ఇదానీం అత్ర పునః టిలోప ఏవ నభవతి. ఏవం నీచ వారణ సంభవే విన్మతోర్లకు టిలోప సామాన్యస్య బాధకః. విన్మతోర్లకు ఇది లుకు టిలోప సామాన్యస్య బాధకః ఇది భాష్యకారేణ ఉక్తం. కిమర్థం భాష్యకారేణ ఏవముక్తం ఇది చేతు, విన్మతోర్లుకు అనంతరం పునః టిలోపః ప్రాప్నోతి, తథా చేత్ స్రజిష్టః ఇది రూపం నసిజ్యతి. అతః విన్మతోర్లుకు ఇది సూత్రేణ కృతః విన్లోపః టిలోప సామాన్యస్య బాధకః భవతి, తదనంతరం ప్రాప్తస్య టిలోపస్యావి బాధకః భవతి ఇత్యుక్తం. యది పూర్వస్థానికమంతరంగం ఇది భవదుక్తరీత్యా అత్ర వ్యవస్థా అస్తి చేత్ తదానీం భాష్యకారాణాం అస్య వచనస్య సుతరాం అసాంగత్యం స్యాత్. అతః
अनेन भाष्येनापि अत्र भवदुक्तं न अयुक्तम् इति पुनः अङ्गशब्दस्य निमित्तपरत्वमेव स्वीक्रियते इति मूलकारेणापि उक्तम्। उत्तरपदाधिकारे एषा परिभाषा प्रवर्तते न वा इति कश्चित् विचारः। उत्तरपदाधिकारे यदि अन्तरङ्गशास्त्रम् अस्ति चेत् तदानीम् अयं इयं परिभाषा प्रवर्तते वा न वा इति। तत्र केचन वदन्ति उत्तरपदाधिकारे इयं परिभाषा न प्रवर्तते इति। अत एव परन्तपः इति रूपं सिध्यति इति। परं तापयति इत्यर्थे परम् इत्युपपदे तपधातोः ण्यन्तात् दिशत्परयोस्तापेः इति सूत्रेण खच् प्रत्ययः। खच् प्रत्यये सति पर तापि आ खच् प्रत्यये अकारे एव शिष्यते। अयं खित् प्रत्ययः भवति। इदानीं खच् ह्रस्वः इत्यनेन अत्र निजन्तस्य नेरन्ति इत्यनेन निलोपः, तदनन्तरं परं तापयति इत्यर्थे अरुद्विषदन्तस्य मुम्। इदानीं खचि ह्रस्वः इत्यनेन ह्रस्वः कृतः, ह्रस्व अनन्तरम् अत्र अरुद्विषदन्तस्य मुम् इत्यनेन मुमागमः। मुमागमे सति परं तप इति च मुम्मु मित्तु मित्वात् अञ्चादिचः परत्वेन आगच्छति। परा इत्यत्र रेफात् परत्वेन अकारः अस्ति, अकारात् परत्वेन अयं मुमागमः आगच्छति। परं तप इदानीं मकारस्य अनुस्वारः अनुस्वारस्य परसवर्णः इत्यनेन परसवर्णे सति परन्तपः इति रूपं भवति। अत्र अरुद्विषदयन्तस्य मुम् इति सूत्रेण विहितः मुमागमः उत्तरपदाधिकारे अस्ति। उत्तरपदाधिकारे अस्ति चेत् अवश्यम् उत्तरपदनिमित्तीकृत्यैव तत्कार्यं भवति। अतः उत्तरपदनिमित्तकत्वेन अत्र मुमागमः बहिरङ्गः भवति। अत्र मोनुस्वारः इत्यनेन यः अनुस्वारः, अनन्तरम् अनुस्वारस्य परसवर्णः इत्यनेन यः परसवर्णः, एते द्वे कार्ये अपि अन्तरङ्गे भवतः। तत्र कारणं तस्य उत्तरपदं निमित्तमस्ति, एतयोः तावत् केवलं तत्र मान्तस्य अनुस्वारस्यात् हलि हल् निमित्तकत्वेन, तदनन्तरम् अनुस्वारस्य यै परसवर्णः चित्र यै परकत्वम्, एतत् सर्वं केवलं वर्णनिमित्तकमस्ति। अतः अन्तरङ्गे अनुस्वारे परसवर्णे च कर्तव्ये, हरुर्दिशदयन्तस्य मुम् इति मुमागमस्य बहिरङ्गस्य असिद्धत्वे अत्र अनुस्वारः परसवर्णोऽपि न भवति, तथा चेत् परं तपः इति रूपमेव भवति। इदानीम् उत्तरपदाधिकारविषये एषा परिभाषा न प्रवर्तते, उत्तरपदाधिकारस्थबहिरङ्गस्य असिद्धत्वम् एषा परिभाषा न बोधयति इति कथनात् अत्र अनुस्वारपरसवर्णौ भवतः, अतः रूपं सिध्यति। अतः उत्तरपदाधिकारे एषा परिभाषा न प्रवर्तते इति केषाञ्चिद् आशयः अस्ति। तत्तु न युक्तम् इति ग्रन्थकारः वदति। तत्र कारणम् अत्र अनुस्वारस्य परसवर्णः, मोनुस्वारः, तदनन्तरम् अरुद्विषदयन्तस्य मुम् इत्यनेन विहितमुमागमः, एतानि सर्वाणि शास्त्राणि त्रिपाद्यामेव सन्ति। त्रिपाद्यां पक्षद्वयेपि एषा परिभाषा न प्रवर्तते इति पूर्वं महता प्रबन्धेन निरूपितमस्ति। अतः अत्र अन्तरङ्गशास्त्रस्य अभावात् लिङ्गाभावात् परिभाषा न प्रवर्तते, तावता उत्तरपदाधिकारे एषा परिभाषा न प्रवर्तते इति कथनं न युज्यते इति ग्रन्थकारः अभिप्रैति। तदनन्तरं कश्चित् नूतनः विचारः, आभीये अन्तरङ्गे आभीयस्य बहिरङ्गस्य अनेन असिद्धत्वं न इति कश्चित् पक्षः अस्ति। आभीयं नाम किम् इति चेत् असिद्धवदत्राभात् इत्यारभ्य, असिद्धवदत्राभात् इति सूत्रं षष्ठाध्याये चतुर्थपादे द्वाविंशतितमं सूत्रमस्ति, ततः आरभ्य पादसमाप्तिपर्यन्तं भादिकारः इत्युच्यते। अत्र
इयं परिभाषा न प्रवर्तते इति। तत्र एवं रीत्या आभीये अंतरंगे कर्तव्ये आभीयस्य बहिरंगस्य अनेन असिद्धत्वं न इति बोधनादेव पपुषः इति रूपं सिद्ध्यति इति वदन्ति। पपुषः इति रूपनिष्पत्तिः एवमस्ति। पाधातोः क्वसु प्रत्ययः, प्रथमतः छन्दसि लिट् इचनेन लिट्, लिट् स्थाने क्वसु प्रत्ययः, क्वसु प्रत्यये पा वस् इति स्थिते, इदानीं लिट् स्थाने अयं वसु प्रत्ययः कृतः, अतः लिट्धातोरनभ्यासस्य इचनेन धातोः द्वित्वं भवति, द्वित्वे पा पा वस्। इदानीम् अभ्यासे ह्रस् अभ्यासस्य ह्रस्वे सति पपा वस्। इदानीं पदस्य विभज्यान्वाख्यानपक्षे अस्मात् शस् प्रत्यये सति पपा वस् अस् इति स्थिते, इदानीं वस् प्रत्ययः अजादिप्रत्ययः, अजादिप्रत्ययपरकत्वात् अत्र यचिभं यकारादिषु अजादिषु कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्यात् इत्यनेन भसंज्ञायाः सत्त्वात् वसोः सम्प्रसारणम् इत्यनेन भसंज्ञकस्य वसोः सम्प्रसारणं भवति इति सम्प्रसारणं भवति। सम्प्रसारणे सति पपा वस् वकारस्य सम्प्रसारणे पपा उ अस् शस् इति भवति। इदानीं सम्प्रसारणाच्च इचनेन पूर्वरूपे सति पपा उस् पपा उस् अस् इति स्थिते, इदानीम् आतोलोपे इति इचनेन आकारलोपे सति पप्पु पप्पु अस् वस्। इदानीं षत्वे पपुष् पपुष् अस् पपुषस् पपुषः इति रूपं भवति। अत्र पपा उस् अस् इत्यवस्थायाम् उकारम् अजादि आर्थदातुकं निमित्तीकृत्य आतोलोपे इति च अजाद्योः आर्थदातुकयोः ङिदिट्योः परयोः आतोलोपः स्यात् इत्यर्थकेन अत्र अजादि आर्थदातुकपरकत्वम् आदाय आतोलोपे इति चेच्छनेन आकारलोपः कृतः। इदानीम् आभीये अन्तरङ्गे आलोपे कर्तव्ये आभीयस्य बहिरङ्गस्य सम्प्रसारणस्य असिद्धत्वे रूपं न सिद्ध्यति, अतः आभीये अन्तरङ्गे कर्तव्ये बहिरङ्गस्य असिद्धत्वं नास्ति इति कथनात् अत्र पपुषः इति रूपसिद्धिः भवति इति एते वदन्ति। तेषां समाधानं ग्रन्थकारः अयं वद ग्रन्थकारः एवं वदति, अत्रापि लिङ्गाभावादेव परिभाषा न प्रवर्तते। परिभाषायाः अन्तरङ्गशास्त्रत्वं लिङ्गम् इति पूर्वेषु पाठेषु उक्तं, तादृशं लिङ्गम् अत्र नास्ति। कारणम् आभीये अन्तरङ्गे समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् इति असिद्धवदत्रावात् इति सूत्रेण तद्दृष्ट्या अस्य एतद्दृष्ट्या तस्य च असिद्धत्वबोधनात् परस्पर असिद्धत्वेन पूर्वं पूर्वेषु पाठेषु अपि उक्तं सत्यन्तरङ्गे बहिरङ्गं सतिबहिरङ्गे अन्तरङ्गम्, एतम् एकं शास्त्रं स्वीकृत्य इदम् अन्तरङ्गम् इदं बहिरङ्गमिति वक्तुं न शक्यते इति उक्तम्। अतः अत्र परिभाषायाः लिङ्गाभावादेव परिभाषा न प्रवर्तते इति। इकोगुणवृद्धिः इति सूत्रे भाष्ये न सिच्यन्तरङ्गं भवति इत्युक्तं, नाम सिच् निमित्तकं कार्यम् अन्तरङ्गं न भवति इति न सिच्यन्तरङ्गम् इत्यस्य अर्थः। अत्र अश्वयीत् इति रूपसिद्धिः एतद्वचनस्य प्रयोजनम्। अश्वयीत् इति रूपं स्विधातोः लुङ्लकारे प्रथमपुरुष एकवचनम् अस्ति। अत्र स्विधातोः लुङि तिप्रत्यये तस्य इतश्च इच्छनेन इकारस्य लोपे अडागमे अस्वित् इति स्थिते, चिलुङि इच्छनेन चिलिप्रत्ययः, चिलेसिच् इच्छनेन सिजादेशः, सिचः आर्धातुकस्येड्बलादेः इच्छनेन इडागमः, तिपः अस्सिजोपृक्ते इच्छनेन
ईडागमः। ईडागमे अस्वि इस् ईत् इति स्थिते इदानीम् अत्र शिचुवृत्तिः परस्मैपदेषु इत्यनेन धातोः वृद्धिः प्राप्नोति, प्राप्ते तस्य निषेधरूपेण ब्यन्तक्षणस्वशाजागृनिस्वेदिताम् इत्यनेन हमयान्तस्य क्षणादेः ण्यन्तस्य स्वयतेः एदितश्च शिचिवृद्धिः न स्यात् परस्मैपदे शिचि वृद्धिः न स्यात् परस्मैपदे शिचि इति कथनात् अत्र वृद्धिः न भवति। तथा चेत् आर्धातुकस्य सार्वधातुकार्धातुकयोः इच्छनेन इडागमे अश्वे इस् ईत् अयादेशे अश्वयु इस् ईत् इदानीं अश्वयि स् इत् इति जाते। इदानीम् इट ईटि इच्छनेन सकारस्य लोपे अनन्तरं सवर्णदीर्घे अश्वयीत् इति रूपं भवति। इदानीं शङ्का अश्वि इस् ईत् इत्यवस्थायां ह्म्यन्तक्षणश्वशाजागृणिस्वेदिताम् इच्छनेन स्विधातोः वृद्धिः निषिद्धा, अतः अत्र वृद्धिः न भवति, गुणः अयादेशश्च कृतः। इदानीम् अस्वि इस् ईत् इत्यवस्थायाम् अत्र वृद्धिः प्राप्नोति, गुणः प्राप्नोति। वृद्धेः निमित्तमस्ति परस्मैपदपरकसिच्, अतः तत् बहिरङ्गं भवति। केवलं सिचेव निमित्तमस्ति गुणस्य, अतः गुणः अन्तरङ्गः भवति। अन्तरङ्गत्वात् गुणे अयादेशे इदानीम् अस्वीय इस् ईत् अस्वीय इस् ईत् इति भवति। इदानीं यकारान्तः अस्ति खलु, अतः ह्म्यन्तक्षणस्वशाजागृणिस्वेदिताम् इति सूत्रे विद्यमानयकारान्तत्वादेव अत्र निषेधः वृद्धिनिषेधः भवति। तदर्थं निषेधे सति अश्वयीतिरु इति रूपं सिद्ध्यत्येव। एवं रीत्या सिद्धे पृथक् स्वीग्रहणं व्यर्थं। हमयान्तस्य इति सूत्रे ह्म्यन्तक्षणे इति सूत्रे स्वीग्रहणं व्यर्थं, तद्व्यर्थीभूय एवं ज्ञापयति न सिच्यन्तरङ्गं भवति इति ज्ञापयति। ज्ञापिते किं भवति, अत्र सिचि निमित्तं कार्यं किमपि अस्ति चेत् तदानीम् अन्तरङ्गं कार्यं न भवति, सिचि अन्तरङ्गं कार्यं न भवति इति कथनात् अत्र सार्वधातुकार्धातुकयोः इच्छनेन गुणः न भवति। गुणः न भवति, गुणः न भवति चेत् अयादेशोऽपि न भवति, अयादेशः न भवति चेत् यान्तत्वं नास्ति। यान्तत्वाभावात् तत्र निषेधस्य अप्राप्तौ, तत्र निषेधार्थं स्वीग्रहणं स्वांसे चरितार्थम्, अतः अत्र नसिच्यन्तरङ्गं भवति इत्यत्र ह्म्यन्तक्षणे इति सूत्रे स्वीग्रहणं ज्ञापकं भवति। अतः नसिच्यन्तरङ्गं भवति इति सिचि अन्तरङ्गकार्यं न भवति इति भाष्यसम्मतमस्ति इति वदन्ति। एतद्विषये नागेशभट्टाः ग्रन्थकर्तारः वदन्ति इदम् अपूर्ववचनं नास्ति भो, नसिच्यन्तरङ्गमस्ति इति वचनम् अपूर्ववचनं किमपि नास्ति। एरणाप्राप्तौ एरणाप्राप्तिन्यायः अस्ति खलु, एरणाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति अपवादस्वरूपबोधिका परिभाषा अस्ति। सा परिभाषा अत्र एवं बोधयति, यत्कर्तृक आवश्यकप्राप्तौ यो विधिः आरभ्यते सतस्य बाधको भवति। अत्र गुणस्य अवश्यं प्राप्तौ आवश्यकप्राप्तौ वृद्धिः आरब्धा, अतः वृद्धिः गुणस्य बाधक एव भवति, अतः गुण एव न प्रवर्तते, अतः तदर्थं नसिच्यन्तरङ्गम् इति वचनं पृथक् नावश्यकं। नसिच्यन्तरङ्गम् इति वचनम् एरणाप्राप्तिन्यायलब्धार्थ अनुवादकं भवति इति नागेशभट्टाः अभिप्रयन्ति। अतः एवं रीत्या असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषायाः सर्वे अंशाः अत्र प्रतिपादितास्सन्ति। एतावता असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा समाप्ता।